तेभ्यः सम्भूतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तधादि तस्य त्वष्टा। ॐ शान्ति शान्ति शान्तिः। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां ददमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपाह्वये श्रीमादेवी जुषताम् आंसोऽस्मितां हिरण्यप्रागलक्ष्मीः प्रचोदयात्। पयनो भूत्वा जुहुय धनमग्निर्धनं वायुर्धनं सूर्यो धनं वशुः धनमिन्द्रो बृहस्पतिवर्णं धनमस्तुते वैनतेयं पिब सोमं सोमं धनः न क्रोधो न दमात्सर्यो न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीमन्मन्दकटाक्षलब्धविभवतु ब्रह्मे श्रीलक्ष्मी।